श्रीगुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविदाशाखां वन्दे वाल्मीकिकोकिलं। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नादाय सीताय पदये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहग्रहीताङ्गं माम् उद्धर भवार्णवात्। एकोनपञ्चाश सर्ग रामनिर्वेद। घोरेण शरबन्धेन बद्धौ दशरथात्मजौ निःश्वसन्तौ यदा नागौ शयानौ रुधिरोक्षितौ सर्वे देवानरश्रेष्ठा ससुग्रीवा महाबला परिवार्य महात्मानो तस्तु शोकपरिप्लुतम् एतस्मिन्नन्तरे राम प्रत्यबुध्यत वीर्यवान् स्थिरत्वा सल्त्वयोगाच्च शरीरसंधानितोऽपि सन् ततो दृष्ट्वा सरुधिरं विषण्णं काडमर्पितं भ्रातरं दीनवदनं पर्यदेवाय दातुराम्। किं नु मे सीतया कार्यं किं कार्यं जीवितेन वा शयानं योज्य पश्यामि भ्रातरं युधि निर्जितं शक्या सीता समानारि मध्यलोके विजिन्वता न लक्ष्मणसमो भ्राता सजीव साम्बरायिकां परित्यक्ष्याम्यहं प्राणान् वानराणां तु पश्यतां यदि पञ्चत्वमापन्ना सुमित्रानन्दवर्धना किं नु वक्ष्यामि कौसल्यं मातरं किं नु कैकयीं कथमम्बां सुमित्रां च पुत्रदर्शनलालसां विवत्सां वेपमानां च रोषन्तीं कुररीमिव कथमाश्वासयिष्यामि यदि यास्यामि तं विनां कथं वक्ष्यामि शत्रुघ्नं भरतं न यशस्विनं भरतं च यशस्विनं मया सह वनं यातो विना तेन गतः पुनः उपालम्बं न शिक्षामि सोडुम्बद सुमित्रयाम् इहैव देहं त्यक्ष्यामि न हि जीवितुमुत्सहे दिङ्मां दुष्कृतकर्माण मनार्यं यत्कृते ह्यसौ लक्ष्मणपदिदश्येते शरदर्पे गदासुवन् त्वं नित्यं सुभिषण्णं मामाश्वसयसि लक्ष्मणा गदासुर्नाद्य शक्नोषि मामार्तमभिभाषितुं येदन्यनिहता युद्धे राक्षसा विनिपातिता तस्यामेव क्षितौ वीर स शेदे निहतः परैं शयान शरदल्पेऽस्मिन् स्वशोणितपरिप्लुता शरजालैश्चितो बाधि भास्करोस्तमिव व्रजन् बाणाभिहत मर्मत्वान्न शक्नोत्य अभिभाषितुं रुजा चाभृतोऽप्यस्य दृष्टिरागेण सूच्यते यदैव मां वनं यान्त अनुयातो महाद्विति अहमप्यनुयास्यामि तथैवैनं यमक्षयम् इष्टबन्धुजनो नित्यं मां च नित्यमनुव्रत इमामद्य गतो वस्तां ममानार्यस्य दुर्दयैं सुरुष्टेनाभिवीरेण लक्ष्मणेन न संस्मरे वरुषं विप्रियं वापि साविदं तु गताचन विससर्जैकवेगेन पञ्चबाणशतानि इषस्त्रेष्वधिकस्तस्मात् कार्तवीर्या च लक्ष्मणा अस्त्रैरस्त्राणि यो हन्यश्चक्रस्यापि महात्मनः सोयु मुर्व्यां हदश्येदे महार्ह शयनोचिता तच्च मिथ्या प्रलप्तं मां प्रवक्ष्यति न संशय यन्मया न कृतो राजा राक्षसानां विभीषणम् अस्मिन् मुहूर्ते सुग्रीव प्रतियातुमितोऽर्हसि मत्वा हीनं मया राजन् रावणो वेद्बलिम् अङ्गदं तु पुरस्कृत्य ससैन्य
ससुहृज्जन सागरं तर सुग्रीवनीलेन च नलेन च कृतं हनुमदा कार्यं यतनैर्दुष्कृतं दुष्करं रणे ऋक्षराजेन दुष्यामि गोलाङ्गुलादिवेन च अङ्गदेन कृतं कर्म मैन्देन विद्युविदेन च युद्धं केसरिणा सङ्ख्ये घोरं सम्पादिना कृतं गवयेन गवाक्षेण शरवेण गजेन च अन्यैश्च हरिभिर्युद्धम् मदर्थे त्यक्तदीविदैं न चातिक्रमितुं शक्यं दैवं सुग्रीवमानुषै यत्तु शक्यं वयस्येन सुहृदा च परं तपकृतं सुग्रीवदल्सर्वं भवदा धर्मभीरुणा मित्रकार्यं कृतमिदं भवद्भिर्वानरर्षभाम् अनुज्ञाता मया सर्वे यथेष्टं गन्तुमर्हता शुश्रूस्तस्य ते सर्वे वानरा परिदेवनम् वर्तयां चक्रुरु अश्रूणि नेत्रैः कृष्णेदरेक्षण ततः सर्वाण्यनीगानि स्थापयित्वा विभीषणम् आजगामगदावाणिस्त्वरितो यत्र राघव तं दृष्ट्वा त्वरितं यान्तं नीलाञ्जनजयोपमम् वानर दुद्रुवः सर्वे मन्यमानास्तु रावणीं निश्चेष्टो विगज्ञानौ रणरेणुसमुत्थितौ शयानौ शरतल्पस्थौ दृष्टुमायाद्विभीषणम् तं राक्षसेन्द्रात्मजय शङ्कया ते निपातितो राजसुधा च दृष्ट्वा विभीषणं दिव्यधिरे च दृष्ट्वा मेघा यदा वायुकदा प्लवङ्गाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकीयायां सहस्रीकायां संहितायां युद्धकाण्डे रामनिर्वेदे नाम एकोनपञ्चाश सर्गा।